नमः मधुवर्कार्धौ इत्यक्षदान् समर्पयामि। ओम आपो इष्टामयो भुवस्तान ऊर्जे दधातना महेरनाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षगाय जिन्वधा आपो जनयथा जनः। ओम आप्याय स्वसमेदुते विश्वतः सोमवृष्णिया भवावादस्य संगते इति क्षीरेण स्तपयामि। ओम दधिक्रावन्न अकारशञ्जिष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरत् प्रण आयोगुंशितारिषदु इति दध्ना स्नपयामि। ओम शुक्रमसि ज्योतिरसि तेजोऽसि देवो वस्सवितोत्पुनात्वच्छिद्रेण पवित्रेण वसोः सूर्यस्य रश्मिभिः इति आद्येन स्नपयामि। ओम मधुवातारुतायते मधुक्षरं दिसिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुदोषसि मधुमत्पार्थिवगुंव्रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुं अस्तु सूर्यः माद्वीर्गावो भवन्तु नः इति मध्ना स्नपयामि। ओम स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवेतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुं अदाभ्यः इति शर्करया स्नपयामि। याः फलिनीर्या अफला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुंहसः इति फलोदकेन स्नपयामि। अभिषेच्य धारयेत्। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः मावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहौ अश्वपूर्वान् रथमध्यां हस्तिनाद प्रबोधिनी श्रियं देवीमुपक्वये श्रीर्मा देवी जुषता सांसोऽस्मिदामिरण्यप्राकारामाद्राञ्जुलन्तीं तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णान्तामिहोपक्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुधारा तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उभयतु मां देव सखः कीर्तिः शमनिना सह प्रातुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे भासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहो अभूतिमसमृद्धिं च सर्वान् निर्णद मे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्गरीषिणी ईश्वरीगुं सर्वभूतानां तामिहोपक्वये श्रियमो ईर्मे भजतो अलक्ष्मीर्मे नश्यतु काममाकूतिं वाचः सत्यमशीमहे पशूनागुं रूपमन्नस्य मयि श्रीश्रयतां यशाः तमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनी आपस्रयन्तु सिग्धानि चिक्लीत वसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आर्द्रां यक्करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः मावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहो शुचिप्रयतो भूत्वा जुहुयादाज्यमन्वः श्रियः पञ्चदशर्जं च श्रीकामः सततं जपेत् आनन्दकर्दमश्चैवा चिक्लीत इति विश्रुताः अर्जयस्ते त्रयः पुत्रा स्वयं श्रीरेव देवता पद्मानने पद्मऊरो पद्माक्षे पद्मशम्भवे त्वं भजस्व पद्माक्षी येन सौख्यं लभाम्यहो अश्वदायि च गोधायि धनदायि महाधने धनं मे जुषदां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्तेष्वाया विपोरधं
प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निवर्णाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिने न क्रोधो न समात्सर्यन्न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षं तु देवि भावरदिवो अभ्रस्य विद्युतः रोहन्तु सर्ववेदान्यवब्रह्मद्विषोजहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षे विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व व्यासा पद्मासनस्तां विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरणमृता शुभ्रवस्तोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणिकचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्राजनयां श्रीरङ्गदामेश्वरी आसीभूत समस्तदेववनितां लोकैकदीपाङ्कुराम् मन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरा त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोभाषमपेतमुद्रां कलेर्वहन्तीं कमलासनस्तां बालाकृकोटिप्रतिभान्द्रनेत्रां वदेहमन्त्वां जगदीश्वरीं ताम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते महादेव्ये च विद्महे विष्णुपत्न्ये च धीमहि तन्नो लक्ष्मीः प्रचोदयातु ॐ जातवेदसे सुनवाम सोममर्राति यतो निदहाति वेदः शनः परुषतति दुर्गानि विश्वा नावेव सिन्धुन्दुरितात्यग्निः तामग्निवर्णान्तवसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टा दुर्गान् देवी गुंशरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्ति मृद दुर्गानि विश्वा पूश्च पृथ्वी बहुला न उर्वे भवातोकायतनयाय शंयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावादुरितादिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूना उदनाजितकं सह मानमुग्रमग्निगो हुमेम वरमात् सधस्तात् शनः पर्षदति दुर्गानि विश्वाक्षामद्देवो अतिदुरितात्यग्निः रत्नोषिगमेद्याद्वरे सनाश्च होता नव्यत्ससत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयि जो निषिक्तं तवेन्द्र विष्णोरणसञ्चरेम नागस्य पृष्ठमभिषं वसानो वैष्णवीं लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयातु ॐ मेधा देवी जुषमाना न आगाद्विश्वाचे भद्रा सुमनस्यमानाः त्वया दुष्टानुदमाना दुरुक्तान् बृहद्वदेम विदथे सुवीराः त्वया जुष्टऋषिर्भवति देवि त्वया ब्रह्मा गतश्रीरुतत्वया त्वया जुष्टश्चित्रं विन्दते वसुसानो जुषस्वद्रविणो न मेधे मेधां मगिन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विनावुभावा दत्तां पुष्करस्रजा अप्सरासु च या मेधा गन्धर्वेषु च यन्मनः दैवीर्मेधा सरस्वती सामान् मेधा सुरभिर्जुषता गुस्वाहा आमान् मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगती जगम्या ऊर्जस्वती पयसा पिन्वमाना सामान् मेधा सुप्रतीकाजुषन्ताम् मयि मेधां मयि प्रजां मय्यग्निस्तेजो दधातु मयि मेधां मयि प्रजां
मयीन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु सरस्वत्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणीः प्रचोदयात्। ॐ अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरो नो भावेभर्म्यहमिन्द्राग्ने अहमश्विनो भा अहं राष्ट्रे संगमानि वसूनां चिकितुषे प्रथमा यज्ञियानां तां मा देवा व्याधदुः पुरुत्रा भूरिस्थात्रां भूर्या वेशयन्तः अहमेव स्वयमिदं वादामि जुष्टं देवानामुतमानोषाणां यं कामये तन्तामुग्रं क्रीणोमि तं ब्रह्माणं तमृषिं तं सुमेधां मया सोन्नामत्यय विपश्याति यः प्राणति य एं शृणोत्युक्तम् अमन्तवो मान्त उपक्षयन्ति श्रुतिश्रोतः श्रद्धेयं ते वदामि अहं रुद्राय धनुराता नोमि ब्रह्मद्विशेषरावेहं तवाउ अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेशा अहं सोमामाहनसं बिभर्म्यहं त्वष्टारमुत पूषणं भगम् अहं दाधामि द्रवेण हविष्माते सुप्राव्या आयजामानाय सुन्वते अहं सुवे पितरामस्य मूर्धन्मम योनिरप्स्वा अन्तः समुद्रे ततो वितिष्ठे भुवानानि विश्वोतामों द्यां वर्ष्मणोपस्पृशामि अहमेव वाता इव प्रवाम्यारभामाना भुवानानि विश्वा परो दिवा पर एना पृथिव्यै तावाति महिम्ना सम्बभूव सरस्वतिव्रतेषु ते दिव्येषु देविधामासु जुषस्व हव्यमाहूतं प्रजां देविररास्वनः इदं ते हव्यं घृतवत् सरस्वतीदं पितॄणां हविरास्या अय्यत् इमानि त उदिता शन्तामानि तेभिर्वयं मधुमन्दस्याम शिवानः सन्तामा भवसु मृडीका सारस्वती माते युयोमसन्दृशाः शन्नो वातो वातु शन्नस्तपतु सूर्याः अहानिशं भावन्तु नः सम्रात्रि प्रतिधीयतां समुषानो व्युच्छतु निर्लक्ष्म्यं ललाम्या अन्निररातिं सुवामसे अथ या भद्रातानि नः प्रजा या अरातिन्नयामसे निररानिं सविता सा विषक्पदोर्निर्हस्तायोर्वरुणो मित्रो अर्यमा निरस्मभ्यमनोमतिरराना प्रेमां देवा आसा विशुः सौभागाय यत्ता आत्मने तन्वान् घोरमस्ति यत्वाकेशेषु प्रतिचक्षानेव सर्वं तद्वाचापाहन्मो वयं देवस्त्वा सवितासु उदयतु ऋष्यापदीं वृषादतीं गोषेधां वेधमामुता विलीढ्यं ललाम्या अन्ता अस्मन्नाशयामसि ॐ रात्रिव्यख्यदायते पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियो ओधिता ऊर्वप्र अमर्त्या निवतो देव्यो उद्वताः ज्योतिषा बाधते तमाः निरुस्वसारमत्श्रुतोषसं देव्या आयते अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महे वृक्षेण वासतिं वयाः निग्रामा आसो अवीक्षत निपद्वन्तो निपक्षिणाः निश्येनाशश्चिदर्थिनाः यावया आवृक्या अम्वृकै यवयस्ते नमोर्म्ये
अथानः सुतरा भव उपमापेऽपि शत्तमः कृष्णं व्यक्तमस्थिता उशरिणेव जातया उपतेगा इवाकारं वृणीष्वदोहितर्दिवः रात्रिस्तोमन्न जिज्ञुषे ॐ स्तुतामया वरदा वेदमाता प्रचोदयन्तां पावमानि द्विजानाम् आयुः प्राणं प्रजां पशुं कीर्तिन्द्रवीणं ब्रह्मवर्चसं मह्यं दत्त्वा व्राजत ब्रह्मलोकम् ओमस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णुऋषिः अनुष्टुप् छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन अभिषेके विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते जयत्वं देवि चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवि कालरात्रि नमोऽस्तु ते मधुकैटभविद्राविविधात्रि वरदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि महिषासुरनिर्नाशि भक्तानां सुखदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्तबीजवधे देवि चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि वन्दिताङ्घ्रियुगे देवि सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि द्विषो जहि स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि चण्डिके सददय्ये त्वामर्चयन्तीह भक्तितः रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि द्विषतां नाशं विधेहि बलमुच्चकैः रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि देवकल्याणं विधेहि परमां श्रियं रूपं देहि जयं देहि यशो देहि द्विषो जहि सुरासुरशिरोर्रत्ननिघृष्टचरणेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि सुरासुरशिरोर्रत्ननिघृष्टिचरणेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं गुरु रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचण्डदण्डदैत्यर्थे चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवि शश्वद्भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचलसुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि इन्द्राणीपति सद्भावपूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवि प्रचण्डदोर्दण्डदैत्यदर्पविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवि भक्तजनोद्दामदत्तानं दोदयेऽम्बिके
रूपं देहि जयं देहि यशो देहि द्विषो जहि पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशते संख्या वरमाप्नोति सम्पदाम् ॐ सहना भवतो सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 जगदम्ब विश्वपालिनी माता की जय माता महाराज्ञी की जय ज्ञान सरस्वती माता की जय उपैतु मां देव सख कीर्तिश्चमनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे लक्ष्मी योगिजनस्य रक्षित जगज्जाले विशाले क्षणे प्रालेयामुपटीरकुङ्कुमलसत्कर्पूरमिश्रोदकैः गोक्षीरैरपि नारिकेलशैलैः शुद्धोदकैर्मन्त्रितैः स्नानं देवि देहमङ्गलतनुं गाङ्गेयकुम्भोद्भवैः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते श्री ज्ञान सरस्वती देवताये नमो नमः शुद्धोदक स्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि जगदम्ब विश्वपालिनी माता की जय माता महाराज्ञी की जय ज्ञान सरस्वती माता की जय అమ్మవారి యొక్క నవరాత్రుల్లో భాగంగా సరస్వతీదేవికి ఇంతవరకు కూడా చాలా విశేషమైనటువంటి పంచామృతాభిషేకము హరిద్రా కుంకుమాభిషేకంచే అమ్మవారి యొక్క సరస్వతీ సూక్తంచే విశేషమైనటువంటి అభిషేక కార్యక్రమాలు జరిగినాయి. ఆ తదనంతరం అమ్మవారికి విశేష అలంకరణ లలితా సహస్రనామాలతో కుంకుమార్చన విశేషమైనటువంటి పూజా కార్యక్రమాలన్నీ కూడా ఉంటాయి. మరి జరిగేటువంటి కార్యక్రమంలో ఒక 2 నిమిషాలు చిన్న విరామం తీసుకొని మళ్ళీ పునః